ॐ मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र चतुर्दशः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्दशे पाठे तत्र सर्वादौ अस्माभिः सङ्ख्यैकवचनाच्च वीप्सायाम् इति सूत्रस्य कश्चन विशिष्टः सिद्धान्तः पठितः। तत्र उक्तं यत् परिमाणशब्दाः वृत्तौ एकार्थाः एव भवन्ति, परन्तु ये तु परिमाणशब्दाः न भवन्ति, घटादयः जातिशब्दाः ये भवन्ति, तेषां तु एकत्वं द्वित्वं बहुत्वं वा नाम ते द्व्यर्थाः बह्वर्थकाः वा भवन्त्येव। द्वित्वं बहुत्वं तेषां भवत्येव। परिमाणशब्दास्तु वृत्तौ एकार्थाः एव भवन्ति, व्याख्यानात् प्रयोगसामर्थ्याच्च। तेन किं तर्हि तत्र उक्तं सङ्ख्यैकवचनाच्च। तेन नाम सङ्ख्यैकवचनाच्च इति कुतः उच्यते नाम घटं घटं ददाति इत्यत्रापि घटशः ददाति इति न स्यात् इति। सम्यक् इति अयं विचारः पठितः। तदनन्तरं वीप्सायाम् इत्यस्य अनुवर्तनमत्रापि वर्तते एव। सङ्ख्यैकवचनाच्च वीप्सायां नैव, तत्तु अत्रैव अस्ति सूत्रे। सत्यं सत्यं वीप्सायाम् इति कुतः उक्तं? यत्र वीप्सा नास्ति तत्र अयं शस् न इत्येव। अतः द्वौ ददाति, अत्र वीप्सा नास्ति, अतः प्रकृते शस् प्रत्ययः न भवति। ततः बह्वल्पार्थात् छस्कारकादन्यत्र स्याम् इत्यस्मात् कारकात् इत्यपि अनुवर्तते एव अत्र। कुतः अनुवर्तनीयः? कारकभिन्नात् यस्य कारकत्वं नास्ति तस्मात् तत्र शस् न स्यात्। यथा द्वयोः स्वामी, अत्र द्विशब्दः यः वर्तते तस्मात् विहिता या षष्ठी ओस्, सा सम्बन्धार्थे विहिता वर्तते इति कृत्वा सम्बन्धः च कारकं न भवति इत्यतः अत्र वीप्सायां सत्यामपि शस् न सम्भवति, न भवति। एतावत् पठित्वा ततः परं प्रतियोगे पञ्चम्यास्तसिः इति सूत्रम् अस्माभिः पठितम्। प्रतिना कर्म प्रवचनीयेन योगे या पञ्चमी विहिता तदन्तात् तसिः स्यात्। तसिः इति प्रत्ययो भवति इति तस्य सूत्रस्य अर्थः दृष्टः। प्रद्युम्नः कृष्णतः प्रति इत्येवम् उदाहरणं दृष्टम्। अत्र कृष्णः प्रतिनिधिभूतः नैव, प्रद्युम्नः प्रतिनिधिभूतः कस्य? कृष्णस्य। वस्तुतः तत्र प्रतिनिधिप्रदाने च यस्मात् इत्यनेन पञ्चमी भवति, अतः कृष्णात् प्रति इति वस्तुतः भवति। प्रद्युम्नः कृष्णात् प्रति नाम कृष्णस्य पक्षात् अयं प्रतिनिधिः वर्तते इति अर्थः भवति। परन्तु प्रकृते तस्मात् तसि प्रत्ययः अपि भवति इति। अतः प्रद्युम्नः कृष्णतः प्रति इत्यपि प्रयोगो भवति इति। ततः आद्यादिभ्यः उपसङ्ख्यानमिति वार्तिकमस्माभिः पठितम्। आदौ आदितः मध्यतः अन्ततः पृष्ठतः पार्श्वतः नाम आद्यादिगणे पठिताः ये शब्दाः तेभ्यः
पञ्चम्यन्तेभ्यः तसि इति प्रत्ययो भवति इति अर्थः दृष्टः। ततः तत्र अयं गणः आकृतिगणः भवति। तेन स्वरेण स्वरतः, वर्णेन वर्णतः इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति। तदनन्तरम् अपादाने जाहीरुहोः इति सूत्रम् अस्माभिः पठितम्। तस्य अर्थः दृष्टः। अपादाने या पञ्चमी तदन्तात् तसिः स्यात्। अतः ग्रामात् आगच्छति, अत्र ग्रामतः इति रूपं भवति। अहीयरुहोः योगे सति तु निषेधः उक्तः, अतः स्वर्गात् हीयते अत्र तसि न भवति। पर्वतात् अवरोहति अत्रापि तसिः न भवति। स्वर्गतः हीयते, पर्वतः अवरोहति इति प्रयोगाः न भवन्ति यदि अपादानार्थे तत्र पञ्चमी वर्तते अथवा अपादाने पञ्चमी वर्तते तर्हि। एवं खलु। ततः अतिग्रहाव्यथनक्षेपेष्वकर्तृतृतीयायाः इति सूत्रम् अस्माभिः पठितम्। अकर्तरितृतीयान्तात् वा तसिः स्यात् इति तस्य अर्थः दृष्टः। तत्र एकैकशः क्रमशः उदाहरणानि दृष्टानि, येषु अर्थेषु अयं तसिः अपेक्षितः तस्य तेषाम् अर्थानाम् इतोपि सम्यक्तया अर्थाः ज्ञाताः। अतिक्रम्य ग्रहः अतिग्रहः, चारित्रेण अतिगृह्यते, चारित्रतः अतिगृह्यते, चारित्रतः इति प्रयोगः तत्र साधितः। चारित्रेण अन्यान् अतिक्रम्य वर्तते इति अर्थः तत्र स्फुटः अर्थः तत्र ज्ञातः। तदनन्तरं द्वितीयः अर्थः अव्यथनम्। अव्यथनशब्दस्य अर्थः उक्तः अचलनं। वृत्तेन न व्यथते, वृत्ततः न व्यथते, तृतीयान्तात् अत्रापि तसि। तदनन्तरं तस्य अर्थः अपि सरलार्थः अपि दृष्टः। वृत्तेन न चलति इति अर्थः। क्षेपार्थे उदाहरणं दृष्टं। क्षेपे वृत्तेन क्षिप्तः, नाम क्षेपार्थे वृत्तेन क्षिप्तः इति भवति विग्रहवाक्यं। वृत्ततः क्षिप्तः इति तसि प्रत्ययान्तं च वाक्यं पक्षे भवति इति। एवं खलु। वृत्तेन निन्दितः, नाम क्षेपो नाम निन्दा। एवं खलु। ततः अकर्तरि इति किं? देवदत्तेन क्षिप्तः। अत्र तु कर्तृतृतीया वर्तते, अतः कर्तृतृतीयान्तात् अयं तसि प्रत्ययो न भवति। देवदत्ततः क्षिप्तः इति न भवति इति तत्र पठितम्। तदनन्तरं हीयमानपापयोगाच्च इति सूत्रम् अस्माभिः आरब्धम्। हीयमानपापयोगात् च इति तत्र अस्य सूत्रस्य अर्थः दृष्टः। हीयमानपापयुक्तात् अकर्तरि तृतीयान्तात् वा तसिः विकल्पेन तसि प्रत्ययः अत्र कृतः। अत्र सूत्रस्य अर्थः अस्माभिः अयं दृष्टः। इतः अग्रे अस्माभिः पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। व्यथ भयसञ्चलनयोः इति चलनार्थाद् ल्युटि व्यथनशब्दः तदाह अव्यथनम् अचलनम् इति क्षेप इति उदाह्रियते इति शेषः। क्षेपो निन्दा। हीयमानपापयोगाच्च हीयमानेति हीयमानयुक्तात् पापयुक्ताच्च इत्यर्थः।
इति व्याख्यायाम् एतावान् भागः च नाम गतपाठस्य अन्ते अयं भागः अस्माभिः स्पृष्टः। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्य अस्य अस्माकं क्रमे एषः 14 पाठः सम्पन्नः। अधुना तावत् तद्धितेषु स्वार्थिकप्रकरणस्य अस्य अस्माकं क्रमे 15 पाठः अग्रिमः पाठः अधुना आरब्धो भवति। अतः तत्र किम् उच्यते अग्रे एतत् सूत्रविषये व्याख्यात्रा तु उक्तं हीयमानयुक्तात् पापयुक्ताच्च। हीयमानः नाम हीयमानशब्दः यः वर्तते तेन सह पापशब्दश्च यः वर्तते तेन यस्य योगः वर्तते तादृशात् शब्दात् तृतीयान्तात् तसि प्रत्ययः विकल्पेन भवति, परन्तु तृतीया तत्र कर्तृर्थेन विहिता भवतु इति सूत्रस्य सम्यक्तया सरलार्थीकरणपूर्वकम् अर्थः बुद्धौ अस्माभिः स्थापनीयः। तत्र अग्रे उच्यते व्याख्यात्रा ननु पूर्वसूत्रे क्षेपग्रहणादेव सिद्धे किमर्थम् इदम् इत्यत आह। एवं किल सूत्रे एव क्षेपग्रहणं कृतं वर्तते खलु, निन्दाग्रहणं। हीयमानं यद्भवति तदपि निन्दितं, पापं यद्भवति तदपि निन्दितमेव। अतः इदं सूत्रं कुतः कथयति क्षेपस्य अविवक्षायामिति। तत्पश्चात् आदौ उदाहरणानि पश्यामः। वृत्तेन हीयते, वृत्तेन पापः। वृत्तं नाम तदेव चारित्र्यं। तेन हीयते नाम वृत्तेन रहितः भवति अथवा वृत्तहीनः चरित्रहीनः चारित्रहीनः भवति। एवं खलु। अतः प्रकृते पश्यन्तु। अपि च पापार्थोऽपि स्वीकृतः। उदाहरणं तु उभयोः समानमेव भविष्यति। वृत्तेन पापः नाम चारित्र्येण एषः पापी वर्तते। अतः वृत्ततः हीयते, वृत्ततः पापः इति तसि प्रत्ययान्तता अत्र वक्तुं शक्यते। वृत्तेन हीयते इति तु भवत्येव, वृत्तेन पापः इत्यपि भवत्येव, परन्तु वृत्ततः हीयते, वृत्ततः पापः इति तृतीयान्तादपि तसि प्रत्ययः भवति। तर्हि पश्यन्तु, अस्माभिः तु मुख्यतया व्यवह्रियते अपादानार्थे तसिः, परन्तु भिन्नभिन्न अर्थेषु तसि प्रत्ययः दृश्यते वाङ्मये। अतः तद्विषये वयं सम्यक्तया अधुना अत्र प्रकरणे पठन्तः स्मः। अधुना अयं पक्षः यः उत्थापितः व्याख्यात्रा सह पठनीयः। ननु पूर्वसूत्रे क्षेपग्रहणादेव सिद्धे किमर्थम् इदम् इत्यतः आह। नाम क्षेपग्रहणादेव सिद्धिर्जायते, तर्हि इदं कुतः उच्यते, किमर्थमुच्यते इत्यतः किमाह। क्षेपस्य अविवक्षायां, मूले पश्यन्तु, क्षेपस्य अविवक्षायामिदं। क्षेपस्य विवक्षा नास्ति अत्र। कस्यचित् वृत्तहीनत्वं वृत्तपापत्वं वा तस्य जनस्य निन्दायाः चिकीर्षया एव उच्येत इति आवश्यकं नास्ति। वा न वा? कदाचित् वास्तविकता कथ्यते, अस्माभिः तस्य निन्दा कर्तव्या इति लक्ष्यम् एव नास्ति।
मानव अतः उक्तमग्रे तत्त्वकथने इत्यर्थः नाम वास्तविकतां वयं कथयन्तः स्मः। अस्माभिः तस्य निन्दनं कर्तव्यं, तस्य प्रशंसनं कर्तव्यम् इति लक्ष्यमेव तत्र न स्थापितं वर्तते। अस्माकं तत्र निन्दार्थबुद्धिरेव नास्ति, अथवा निन्दाबुद्धिरेव नास्ति। अस्य निन्दा कर्तव्या इति अस्माकं तत्र न सुतरां लक्ष्यं वर्तते। एवं खलु। अथ तत्रापि यत्र क्षेपार्थः नास्ति, तत्त्वकथनं वर्तते, तत्रापि तृतीयान्तात् तसिः भवतु एतदर्थम् अयम् आरम्भः इति अग्रे कथयति। क्षेपे तु पूर्वेण सिद्धं, क्षेपार्थे तु अतिग्रहविधनक्षेपेषु अकृततृतीयायाः इत्यनेन एव सिद्धम् इति कश्चन विशेषः। तदनन्तरम् अकर्तरि इति किं, तस्यापि अत्र अनुवर्तनं भवति खलु। अतः तत् कुतः उच्यते? देवदत्तेन हीयते, एवं खलु। नाम देवदत्तेन हीयते अथवा देवदत्तेन पृथग्भूयते अथवा देवदत्तेन तत्र त्यज्यते, नाम ओहात्यागे अर्थे अस्ति खलु धातुः। अतः प्रकृते यथा देवदत्तेन गम्यते इत्यादीनि वाक्यानि कथयामः खलु, तत्र देवदत्तेन इति कर्तृतृतीया भवति खलु। तद्वत् प्रकृते अपि देवदत्तेन हीयते इत्यत्र देवदत्तेन इति कर्तृतृतीया वर्तते। कर्तृतृतीयान्तात् तु तसि प्रत्ययो न भवति इति तत्र अकर्तरि इत्यस्य अनुवृत्त्या सः नियमः अत्रापि परिपालनीयो भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयं तावत् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते षष्ठ्याव्याश्रये इति। षष्ठ्याः एवं भवति प्रथमं पदं। पञ्चम्यन्तम् इदं पदं, पञ्चमी विभक्तेः एकवचनान्तं भवति। व्याश्रये इदं तु सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक् प्रकृते प्रतियोगे पञ्चम्यास्तसिः इत्यस्मात् तसिः इत्यनुवर्तते। बफल्पार्थात् स्कारकादन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। व्याख्याता किं कथयति? नानापक्षसमाश्रयणे इति मूले सूत्रार्थं पश्यामः। षष्ठ्यन्तात् वा तसिः नानापक्षसमाश्रयणे इति। तत्र व्याश्रयः इत्यस्य अर्थः उक्तः वर्तते। को नाम व्याश्रयः इति चेत् नानापक्षसमाश्रयणम् अथवा भिन्नानां पक्षाणाम् अवलम्बनम्। एतादृशः अर्थः यदि विवक्षितः भवति अथवा एतादृशे अर्थे गम्यमाने षष्ठ्यन्तात् प्रातिपदिकात् तसि प्रत्ययः अन्यतरस्यां भवति, अर्थात् विकल्पेन भवति इति। सम्यक् तदेव च कथयति। नानापक्षसमाश्रयणे इति सर्वसाधारण्यं विहाय एकपक्षाश्रयः इति यावत् इति। नानापक्षसमाश्रयणे इत्युच्यते। तर्हि प्रकृते नाम सर्वसाधारणस्य यः पक्षः वर्तते तान् पक्षान् न, परन्तु कस्यचित् भिन्नस्य
अथवा भिन्नानां पक्षाणाम् अथवा भिन्नानां नूतनानां पदानाम् आश्रयणम्। अस्तु, तद् व्याख्याता कथनस्ति खलु, सर्वसाधारण्यं विहाय एकपक्षाश्रये इति यावत्। परन्तु एकपक्षाश्रये इति एतादृशः अर्थः यः उक्तः सः अर्थः स्यात् वा? यतोहि मूले किमुक्तं, नानापक्षसमाश्रयणे इत्युच्यमानं वर्तते। षष्ठ्यन्तात् वातसिः स्यात् नानापक्षसमाश्रयणे इति। अस्तु, उदाहरणे इतोपि स्पष्टता भविष्यति। अत्र नानापक्षसमाश्रयणं वा अथवा व्याख्यात्रा यदुच्यमानं वर्तते, किं सर्वसाधारण्यं विहाय एकपक्षाश्रयः इति यावत्, अथवा मूले यः अर्थः उक्तः, व्याख्यात्रा च या व्याख्या क्रियमाणा वर्तते, तयोः किञ्चन साम्यम् अस्ति वा इति द्रष्टव्यं वर्तते। अग्रे कथयति, स्वीयत्वेन परिग्रहः। पक्षः अर्थात् स्वीयत्वेन परिग्रहः, नाम स्वीयम् इदं स्वीयं वर्तते, तत्र स्वीयत्वं मम वर्तते इति कृत्वा परिग्रहः नाम तस्य ग्रहणम् अथवा कथनम्, उपस्थापनं वा। उदाहरणं पश्यामः, तेन इतोपि रहस्यम् अत्रत्यं स्फुटं भविष्यति। किमुच्यते, देवा अर्जुनतः अभवन् इत्यस्ति। वस्तुतः देवाः अर्जुनेन अभवन् एवं रीत्या तृतीया भवति खलु। नैव नैव, देवाः अर्जुनस्य अभवन्, यथा षष्ठ्यन्तात् उच्यमानं वर्तते, अत्र तृतीया तु निवृत्ता, षष्ठ्याः इत्युच्यते। नाम देवजनाः ये वर्तन्ते, देवताः वा याः वर्तन्ते, ताः अर्जुनस्य पक्षे स्थिताः। नाम तत्र नानापक्षाः वर्तन्ते चेदपि ते अर्जुनस्य पक्षं स्वीकृतवन्तः, एवं सङ्गतिः। पश्यन्तु अधुना मूले सूत्रार्थः यः कृतः, नानापक्षसमाश्रयणे, नानापक्षेषु समाश्रयणं कस्यचित् एकस्य इति अर्थः अत्र अवगन्तव्यः। साक्षात् मूले पदं यदि स्वीकुर्मः तर्हि तस्य तु अयमर्थः अवगम्यते, ओह् बहवः पक्षाः समाश्रीयन्ते यदा तदा, तथा न, व्याख्याता एव सम्यक् कथयन्नस्ति। यदा उदाहरणं वयं पश्यामः तदा ज्ञायते, किं सर्वसाधारण्यं विहाय एकपक्षाश्रयः इति यावत् इति उक्तं किल। ततश्च पक्षः स्वीयत्वेन परिग्रहः इत्युक्तमेव। तद् उदाहरणस्य अर्थज्ञानेन इतोपि सूत्रार्थः यत्र स्फुटतां गच्छन् वर्तते। अर्जुनस्य पक्षे देवाः आसन् इत्यर्थः। तैः नानापक्षाः दृष्टाः, तथापि ते अर्जुनस्यैव पक्षं स्वीकृतवन्तः इति भावः। अपरम् उदाहरणम्, आदित्याः कर्णतो भवन् इति। आदित्याः नाम सूर्याः, एवं खलु। केचन तादृशाः ब्रह्मचारिणः येषाम् अखण्डब्रह्मचर्यं भवति, तेषामपि आदित्यः इति नाम भवति। अतः ते जनाः कर्णतः अभवन्, अर्थात् पश्यन्तु अग्रे अर्थः उक्तः वर्तते, सूर्याः कर्णस्य पक्षे आसन् इत्यर्थः। महाभारते प्रसिद्धौ इमौ उभौ अपि नायकौ इति वयं जानीमः। अतः आदित्याः कर्णस्य पक्षे आसन् इति तु उच्यते एव, परन्तु कर्णतः अभवन् इत्यपि तत्र प्रयोक्तुं शक्यते। तदेव तृतीयान्तात् तसिः एषः विकल्पेन इति भावः। सम्यक्, इत्येवम् उदाहरणद्वयं मूले उपस्थापितं। ततः अग्रे कथयति, व्याश्रये किं वृक्षस्य शाखा।
प्रकृते व्याश्रयो नास्ति, एवं किल। वृक्षस्य शाखाः नाम अत्र व्याश्रयार्थः नाम नानापक्षसमाश्रयणार्थः न गम्यमानः एव वर्तते। अतः वृक्षस्य इति तथैव स्थास्यति, तावदेव। एवं खलु, तत्र वृक्षतः शाखाः इति वक्तुं न शक्यते इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अत्र अग्रिमं सूत्रं वयं पठामः। अग्रिमं च सूत्रं भवति एवं: रोगाच्चापनयने इति। रोगात् इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति, अपनयने इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र सूत्रार्थः कर्तव्यः, परन्तु प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। षष्ठ्या व्याश्रये इत्यस्मात् षष्ठ्याः इत्यनुवर्तते, तत् पञ्चम्यन्तं पदम्। प्रतियोगे पञ्चम्यास्तसिः इत्यस्मात् तसिः, बफल्पार्थात् छस्कारकादन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्यां, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एते च अन्ये अधिकाराः अत्र लभ्यन्ते। सम्यक्। तत्र सूत्रार्थः मूले अवलोक्यतां। रोगवाचिनः नाम रोगवाचकः यः शब्दः षष्ठ्यन्तात् वा नाम सः रोगवाचकः शब्दः षष्ठ्यन्तः यदि वर्तते, तस्मात् वा तसिः चिकित्सायां नाम विकल्पेन तसि प्रत्ययो भवति। कदा? चिकित्सार्थे गम्यमाने इति। एवं खलु। तत्र कथयति व्याख्याता, रोगस्य प्रतिकारः चिकित्सा, प्रतीकारः चिकित्सा। एवं खलु। प्रतीकारः नाम आगतः रोगः, इदानीं तस्य निवृत्तिः कर्तव्या कथञ्चित् पथ्यापथ्यविचारपूर्वकं। कथयति प्रवाहिकातः नाम उदाहरणं दत्तं खलु, प्रवाहिकातः कुरु। एवं खलु। कथयति अग्रे, विषूचिका प्रतिकारम् इत्यर्थः। प्रवाहिकातः कुरु नाम विषूचिका रोगः एकः कश्चन, यथा कोरोना वैरस्, तथा कदाचित् अयमपि रोगः भवति स्म। हैजा इति हिन्द्यां वदन्ति, आङ्ग्लभाषायां न ज्ञायते। किमुच्यते अग्रे, प्रतीकारम् अस्याः कुरु इत्यर्थः। नाम अस्याः प्रवाहिकायाः प्रतिकारं कुरु नाम चिकित्सां कुरु, अपनयनं कुरु इत्यर्थः। प्रतीकारः अपनयनं, रोगाच्चापनयने इति खलु उक्तम्। अतः प्रवाहिका इति शब्दात् तसि प्रत्ययः भवति षष्ठ्यन्तात्। प्रवाहिकातः कुरु इति तत्र सम्भवति रूपम्। समीचीनं। ततः तत्र प्रत्युदाहरणं प्रस्तूयते, पृच्छ्यते, अपनयने किं प्रवाहिकायाः प्रकोपनं करोति। नाम अपनयने इति कुतः उच्यते? एतदर्थमुच्यते यत् अत्र अपनयनार्थः नास्ति। यत्र अपनयनार्थः नास्ति तत्र तस्य प्रत्ययोऽपि न भवति। प्रवाहिकायाः प्रकोपनं करोति। कः करोति नाम तादृशः कश्चन आहारः अथवा तादृशः कश्चन आचारः यः एतां प्रवाहिकां नापनयति, परन्तु
प्रकोपनं तु करोति, नाम इतोपि वर्धयति। अतः प्रकृते तत्र तसि प्रत्ययः षष्ठ्यन्तात् न भवति। अपनयनार्थः नितान्तमपेक्षितः, तत्रैव अयं तसि प्रत्ययः भवति इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं यद्वर्तते तदस्माभिः असकृच्छ्रुतं वर्तते, नाम असकृतश्रुतं वर्तते। तत्र प्रकरणे एतस्य सूत्रस्य चर्चा अस्माभिः एतावता असकृत्कृता वर्तते, परन्तु पठनं तु तस्य सूत्रस्य अधुनास्ति क्रियमाणम्। सूत्रं वर्तते सम्पद्य कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः इति। सूत्रस्य पदपरिचयः आदौ कर्तव्यः। कृभ्वस्तियोगे सप्तम्यन्तं पदं भवति। च्विः नैव, ततः पूर्वं सम्पद्यकर्तरि इत्यपि सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। च्विः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आहत्य त्रीणि पदानि अस्मिन् सूत्रे भवन्ति। प्रत्ययः, परश्च, ज्ञाप्रातिपदिकात् तद्धिताः इति एते अधिकाराः अत्र लभ्यन्ते। समीचीनम्। अस्य सूत्रस्य अर्थं पश्येम इत्यतः पूर्वम् अस्य सूत्रस्य अर्थकरणाय अपेक्षितं भवति यद्वार्तिकं प्रामुख्येन, तद्वार्तिकम् अस्माभिः अत्र नितान्तं ज्ञेयं भवति। तत्र तद्वार्तिकं प्रति अपि गमिष्यामः। व्याख्याता तु तस्यैव आरम्भं कुर्वन्नस्ति साक्षात्। कथयति अभूतेति, मूले उक्तं खलु वार्तिकम्, अभूत तद्भाव इति वक्तव्यम्, एवं किल। नाम अयं च्विप् प्रत्ययः, येन कः प्रत्ययः विधास्यते? च्विप् प्रत्ययः, सर्वलोपी प्रत्ययः अयं च्विः। अभूत तद्भाव इति वक्तव्यम्। अभूत तद्भावे सप्तम्यन्तं पदं भवति वार्तिके, इति अव्ययपदं भवति। वक्तव्यम् इति तु प्रथमान्तं भवति। समीचीनम्। इदानीम् अभूत तद्भावार्थे अयं च्विप् प्रत्ययः भवति। केभ्यः भवति इति सर्वं वक्ष्यते, एवं खलु। केभ्यः भवति एतदर्थम् अस्माभिः केभ्यः भवति अथवा केषां योगे भवति तदर्थं सूत्रे विद्यमानानि यानि पदानि सन्ति तेषां विग्रहोऽपि ज्ञेयः भवति। अतः तदपि आदौ पश्यामः एव। कृश्च भूश्च, नाम प्रथमं पदमस्ति खलु कृभ्वस्ति योगे, तत्र तस्य विग्रहः एवं कृच भूच अथवा कृश्च भूश्च अस्तिश्च कृभ्वस्तयः, तेषां कृभ्वस्तिनां योगः, कृभ्वस्तियोगः अथवा कृभ्वस्तिभिः योगः, कृभ्वस्तियोगः, तस्मिन् कृभ्वस्तियोगे सम्पद्यस्य कर्ता सम्पद्यकर्ता, तस्मिन् सम्पद्यकर्तरि, एवं षष्ठी समासः अत्र भवति। च्विः नाम एते कृ भू अस् एते त्रयः धातवः ये वर्तन्ते तेषां योगे अयं च्विप् प्रत्ययः भवति इति। अस्तु, इदानीम् आगच्छन्तु वार्तिकं प्रति। अभूत तद्भाव इति वक्तव्यम्। कथयति येन रूपेण प्राग् अभूत तद्भावः बोध्यमानः वर्तते। नाम कोऽयम् अभूत तद्भावः? कथयति येन रूपेण प्राग् अभूतम्,
नाम येन रूपेण प्राग् अभूतम्, अभूतं नाम कोऽर्थः? न भूतम् अभूतम्, एवं खलु? नाम यस्य रूपस्य पूर्वं विद्यमानत्वं नासीदिति भावः। येन रूपेण प्राक् अभूतं यद्वस्तु तस्य तद्रूपप्राप्तौ इत्यर्थः। मया नाम अन्वयदोषः जातः, अथवा सत्यं मम कथने मया तेन प्रकारेण वाक्यम् उक्तं यत् अन्वयः इतस्ततः गतः। येन रूपेण प्राग् अभूतं यत्, अभूतं यद्वस्तु, एतावत्पर्यन्तम् एकमेव, एका एव अत्र आकाङ्क्षा अथवा योग्यता अथवा अन्वयः। येन रूपेण प्राग् अभूतं यद्वस्तु, नाम अन्वयमुखतया यदि कथयामि तर्हि यद्वस्तु प्राग् अभूतं येन रूपेण तस्य तद्रूपप्राप्तौ इत्यर्थः। नाम वस्तु किमपि वर्तते, तेन वस्तुना नाम तस्य वस्तुनः यद्रूपं वर्तते तत्तु अस्ति एव, परन्तु तस्य वस्तुनः यद्रूपं नास्ति, तस्य तद्रूपप्राप्तौ, यद्रूपं तस्य नास्ति, तस्य यन्नास्ति रूपं तस्य रूपस्य प्राप्तौ सति इति भावः। विस्तरस्तु उदाहरणे अपि स्फुटः भविष्यति। प्राप्तौ इत्यर्थः। सम्यक्। कस्य? अभूततद्भावः इत्यस्य। अभूतस्य तद्भावः, न भूतम् अभूतम्, एवं खलु? मूले एकः तकारः अतिरिक्तः जातः अस्ति मम पुस्तके। भवतां पुस्तके यदि सम्यक् अस्ति तर्हि क्लेशः नास्ति। तत्र मूले अभूततद्भावः एवं तु नास्ति खलु? अतः तत्र एकः तकारः अतिरिक्तः इति मम मतिः। पाठभेदं यदि पश्यन् अस्मि तर्हि तु अभूततद्भावः, परन्तु इत्थमेव अस्ति, प्रसिद्धिरस्ति, अस्माभिः इत्थमेव श्रुतं। सङ्गतिरपि एवमेव वर्तते। अतिरिक्ततकारे किं प्रयोजनं? किमपि प्रयोजनं नास्ति, अनिष्टता एव अस्ति। अभूततद्भावः, अभूततद्भावः इत्येव अस्तु, बहु नाम। तर्हि अभूतस्य तद्भावः, अभूततद्भावः, तस्य च अर्थः उक्तः। येन रूपेण प्राग् अभूतं यद्वस्तु तस्य तद्रूपप्राप्तौ इत्यर्थः। किमपि वस्तु यथा पूर्वं, नाम येन रूपेण पूर्वं नास्ति विद्यमानं, तेन तस्य रूपस्य प्राप्तौ, अभूततद् अथवा प्राप्तिः, प्राप्तौ इत्युक्तं, प्राप्तौ तत्र तस्य अभूततद्भावः जातः वर्तते इति वयं कथयामः। सम्यक्। इति लक्षणं विस्तरस्तु उदाहरणे स्फुटीभविष्यति। कथयति अग्रे, एवञ्च प्रकृतिस्वरूपमेव विकाररूपम् आपद्यमानम्, इतोपि सरलतया कथयन् अस्ति। प्रकृतिस्वरूपं यद्वर्तते तदेव विकाररूपम् आपद्यमानं, नाम विकाररूपं प्राप्यमानं, विकारभेदेन विवक्ष्यते। नाम विकारभेदेन तस्य विवक्षा क्रियते अभूततद्भावेन। विस्तरस्तु उदाहरणे स्फुटीभविष्यति। नाम अर्थस्य विस्तारः। यद्यपि शुक्ली भवति, कृष्णी भवति, शुक्लीकरोति, कृष्णीकरोति, मालीकरोति इत्यादयः प्रयोगाः भवद्भिः श्रुताः स्युः, तस्य सामान्या कल्पनापि बुद्धौ स्यादेव। अतः निश्चयेन अत्रापि अवगमनं भविष्यत्येव, क्लेशो न स्यात् इति चिन्तयामि। समीचीनम्। अग्रे कथयति, सम्पद्यकर्तरीत्येकं पदम्। एवं खलु? इति एकं किञ्चन पदं वर्तते, तदुक्तमेव। सम्पदनं इदानीं नाम अभूततद्भावम् उक्त्वा इदानीं सूत्रे विद्यमानानि यानि पदानि सन्ति तेषामपि अर्थपरिचयं कारयन् अस्ति।
सम्पद्यकर्तरि इति एकं पदं तर्हि सम्पद्यकर्तरि इति एकं पदं तर्हि सम्पद्यन्नाम किं सम्पद्यस्य कर्ता सम्पद्यकर्ता सम्पद्यकर्तरि सम्पद्यन्नाम किं कथयति सम्पदनं सम्पदनं सम्पद्यः सम्पद्यः इत्यस्य व्युत्पत्तिम् अथवा तत्र प्रकृतिप्रत्ययं तत्रापि कथयति किम् अस्ति कथयति पश्यन्तु सम्पूर्वकात् पदधातोः अदेव निपातनात् भावे कृतसंज्ञः शः एवं खलु कृतप्रत्ययाः भावेन भवन्ति तथापि प्रकृते कर्तरि कर्तरि एव भवन्ति तद् कृदन्तप्रकरणे अस्माभिः ज्ञास्यते एवं किल एवं तर्हि किमुक्तं सम्पद्यमाने वर्तमानात् नैव व्युत्पत्तिः उच्यमाना आसीत् खलु सम्पूर्वकात् नाम सम उपसर्गः वर्तते पदधातुः वर्तते अतएव निपातनात् नाम प्रकृतसूत्रे निपातनवशादेव सम्पद् एतस्मात् कृतसंज्ञकः शः प्रत्ययः भवति दिवादिगणीयः अयं धातुः इति कृत्वा दिवादित्वात् श्यन् इति कथयन् अस्ति तर्हि सम्पद् य सम्पद्य श्यनः य अवशिष्यते अयं च कृतः श इति यः वर्तते तस्य अवशिष्यते उभयोः पररूपत्वात् सम्पद्य इति नामपदम् अथवा प्रातिपदिकं सिद्धं भवति सम्यक् अग्रे उच्यते सम्पद्यस्य कर्ता इति षष्ठीसमासः तद् विग्रहवेलायामपि पूर्वमुक्तमासीत् परन्तु तद् व्याख्यात्रापि उच्यमानं वर्तते अस्माभिः अधुना पठ्यमानं वर्तते सम्पद्यस्य कर्ता इति षष्ठीसमासः नाम यस्य सम्पादनम् अथवा सम्पत्तिः अथवा तत्र सम्पद्यमानत्वं जायमानं वर्तते तस्य कर्ता सम्पद्यकर्तरि अग्रे उच्यते सम्पद्यमाने वर्तमानादिति यावत् इति सम्पद्यमाने वर्तमानात् नाम सम्पद्यमाने वर्तमानः यः वर्तते तस्मात् कथयति केन रूपेण कस्य सम्पत्तिः इत्याकाङ्क्षायां सम्पत्तिः नाम तदेव निष्पत्तिः अथवा सम्यक्तया पत्तिः केन रूपेण कस्य सम्पत्तिः इति आकाङ्क्षायाम् अभूत तद्भावेति वार्तिकात् प्रकृतेर्विकाररूपेण सम्पत्तिरिति लभ्यते प्रकृतिः या वर्तते तस्याः विकाररूपेण सम्पत्तिः नाम जायमानत्वम् इति लभ्यते इति अर्थः अत्र उपलब्धो भवति अग्रे कथयति तत्र विकारवाचकादेव प्रत्ययः इति न तु प्रकृतिवाचकात् विकारवाचकादेव प्रत्ययो भवति प्रकृतिवाचकात् तु न भवति व्याख्यानात् इदं सर्वमपि उदाहरणे स्फुटीभविष्यति तथा च फलितमाः नाम एतावत् सर्वं विचिन्त्य वार्तिकं बुद्धौ संस्थाप्य अन्यत् सर्वमपि यदपेक्षितं तद्बुद्धौ संस्थाप्य ततः फलितमाः नाम तदनन्तरम् अत्र सूत्रार्थं कथयति किं कथयति विकारात्मताम् इत्यादिना मूले द्रष्टव्यः सूत्रार्थः किमुक्तं विकारात्मतां प्राप्नुवत्यां प्रकृतौ इत्यस्ति नाम विकारं प्राप्नुवती वर्तते या प्रकृतिः विकारात्मकतां प्राप्नुवत्यां प्रकृतौ वर्तमानात् विकारशब्दात् नाम विकारशब्दः यः वर्तते तस्मात् स्वस्य अर्थे स्वार्थे चिर्वा स्यात् नाम चिप्रत्ययो भवति कदा करोत्यादिभिर्योगे सम्पद्यकर्तृच्विः कृभ्वस्ति योगे नाम कृ धातु भूधातु अस् धातुश्च एतेषां योगे योगः तु एतेषामेव धातूनाम् अपेक्षितः एवं खलु
ततः एतावता सूत्रार्थः ज्ञातः। परन्तु व्याख्याता अत्र इतोपि कथयन् अस्ति। वर्तमानादिति मूले उक्तं खलु विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात्, अर्थात् विकारवाचकशब्दस्य वर्तमानात् इत्यस्य अर्थं कथयन् अस्ति। विकारवाचकशब्दस्य प्रकृतौ गौण्यावृत्त्या विद्यमानत्वं बोध्यम् इति। नाम विकारवाचकः यः शब्दः वर्तते तस्य प्रकृतौ गौणीं वृत्तिं पुरस्कृत्य विद्यमानत्वं बोध्यम् उक्तं खलु विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात्। एवं खलु यद्यपि प्रकृतिः या वर्तते तस्यां विकारः न वर्तते, अर्थात् शब्दरूपिणी या प्रकृतिः वर्तते तस्यां विकारत्वं भवति वा? विकारत्वम् अविकारत्वं तु द्रव्ये भवति। एवं खलु परन्तु प्रकृते गौण्यावृत्त्या विद्यमानत्वं बोध्यं। विकारवाचकशब्दस्य प्रकृतौ गौणीं वृत्तिं पुरस्कृत्य विद्यमानत्वं बोध्यम्। एवं खलु नाम उपचारविशेषेण इति भावः। लक्षणया वा इति भावः। एवं खलु अग्रे उक्तं करोत्यादिभिः, मूले उक्तं खलु करोत्यादिभिः। तर्हि के ते त्रयः एते भवन्ति ते के? डुक्रियकरणे भूसत्तायाम् अस्भुवि इति धातुभिर्योगे सति इत्यर्थः। एतैः धातुभिः यदा योगः कृतः भवति तदा सम्यक् च्विर्वा नाम च्विप् प्रत्ययः भवति, विकल्पेन भवति। एवं खलु कथयति च्विप् प्रत्यये चकारः इत्, चकारस्य इति संज्ञा भवति। इकारः उच्चारणार्थः, तत्र उच्चारणे सौकर्यं भवतु असौकर्यं मा भवेत्, तदर्थम् इकारः उच्चारणार्थः स्वीकृतः। एवं किल। अवशिष्टः वकारः, तस्यापि लोपः अग्रे वक्ष्यते। वेरप्रुक्तस्य इति अस्माभिः पूर्वं पठितमेव वर्तते, पठितपूर्वं तदपि वक्ष्यते। सम्यक्। एवञ्च तत्र अकृष्णः कृष्णः सम्पद्यते तं करोति कृष्णी करोति इत्यादीनि उदाहरणानि अग्रे सम्पादनीयानि वर्तन्ते, साधनीयानि वर्तन्ते। तत्र अभूततद्भावार्थे गम्यमाने च्युप् प्रत्ययः एतेन एव भविष्यति, यत् सूत्रम् अस्माभिः अधुनैव पठितं। परन्तु अन्यस्यापि सूत्रस्य तत्र एकस्य प्रवृत्तिर्भवति। तच्च सूत्रं किं तद् अग्रे अत्र अस्ति अधुना उच्यमानम्। सूत्रं वर्तते अस्य चौ इति। एतावता कृभ्वस्तियोगसम्पद्ये कर्तृच्विः इति यत् सूत्रं पठितं तस्य अर्थमपि वयं बुद्धौ स्थापयेम। ततश्च अस्य चौ इति सूत्रमपि पठिष्यामः। अस्य चौ इत्यस्य सूत्रस्य सम्यक्तया अवगमनं कृत्वा ततः उदाहरणसिद्धौ तु क्लेशः एव न भविष्यति। एवं किल। अग्रे कथयति ईत् स्यादिति। परन्तु ततः पूर्वं पश्यन्तु, सप्तमाध्यायः वर्तते, चतुर्थः पादः वर्तते 32 इदं सूत्रं भवति अस्य चौ। किमुच्यते तत्र? अस्य इति षष्ठ्यन्तं वर्तते, नाम आदौ पदपरिचयं प्राप्नुमः। चौ इति सप्तम्यन्तं वर्तते। एवं किल। प्रकृते ईघ्राध्मोः इत्यस्मात् सूत्रात् ई अनुवर्तते, तद् व्याख्यात्रापि वक्ष्यते। अङ्गस्य इत्यस्मिन् अधिकारे इदं सूत्रं भवति। ईत् स्यादिति मूले पश्यन्तु। अस्य चौ अवर्णस्य ईत् स्यात् चौ
अस्य अस्य अर्थात् अवर्णस्य, न तु तत् षष्ठ्यन्तं वर्तते इदम् इति शब्दस्य, न। इदं षष्ठ्यन्तं तु अ इत्यस्य वर्तते, अ इति व्यञ्जनं यद् वर्तते किल, तस्मात् इदं वर्तते। अस्य समीचीनं। च्वौ इति तु सप्तम्यन्तमुक्तमेव। आं, सूत्रार्थः अवर्णस्य ईत् स्यात् चौ, चौ इति सप्तम्यन्तमस्ति इति कृत्वा तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा अत्र उपतिष्ठते। एवं किल, अर्थात् निमित्तसप्तमी अत्र भवति। अस्तु, कथयति ईघ्रात्मोः इत्यतः तदनुवृत्तेरिति भावः, नाम ईत् स्यात् इति अर्थः कुतः आगतः? ईघ्रात्मोः इत्यस्मात् सूत्रात् तदनुवर्तते, अतः अयं सूत्रार्थः लब्धः। एवं खलु व्याख्याताग्रे इङ्गितं करोति, वेर्लोप इति मूले उक्तं, वेर्लोपः अर्थात् च्वि इत्यस्य वि इति अवशिष्यते, तस्यापि व इत्येव यः अन्ततः अवशिष्यते अपृक्तभूतः, तस्य लोपः भवति। केन उच्यते? वेरपृक्तस्य इत्यनेन इति शेषः, वेरपृक्तस्य इत्यनेन भवति लोपः इति। एवं किल। ततः अग्रे उच्यते च्यन्त्वत्वात्, च्य इति वक्तव्यं वस्तुतः, च्य इति नास्ति, च्व्य च्व च्वि च अनन्तरं तत्र व अपि पठनीयः वस्तुतः। भवतां पुस्तके अस्ति चेत् क्लेशो नास्ति, अन्यथा सः वकारः तत्र अपेक्षितः। च्यन्त चि चि इति तु नास्ति, च्वि इति वर्तते। व्याख्यात्रा तु सम्यक् उक्तं, च्व्यन्तत्वात् अव्ययत्वम् इति मूले उक्तं खलु, च्व्यन्तत्वात् अव्ययत्वं, च्विप्रत्ययान्तानामपि अव्ययत्वं भवति। कुतः? कथयति, पठितां व्यवस्थां स्मारयति। ऊर्यादिचुडाचश्च इति निपातत्वात् स्वरादिनिपातमव्ययम् इत्यर्थः। एवं खलु, ऊर्यादिचुडाचश्च च्वि, तत्सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। ऊर्यादिच्विडाचश्च च्वि, च्विप्रत्ययान्ताः ये भवन्ति तेऽपि निपातसंज्ञकाः भवन्ति। निपातसंज्ञकाः ये, तेषां तु अव्ययत्वं सुतरां भवति वा न वा? स्वरादिनिपातमव्ययम् इति आरम्भे एव पठ्यते, अष्टाध्याय्यां, नाम आरम्भपादे एव पठ्यते। कथयति, तद्धितश्च सर्वविभक्तिः इत्यत्र शस्प्रभृतयः प्राक् समासान्तेभ्यः इति परिगणितेषु अन्तर्भावात् अव्ययत्वमिति केचित्, नाम केचन प्रकारान्तरेण अव्ययत्वं स्वीकुर्वन्ति। तद्धितश्च सर्वविभक्ति इत्यत्र परिगणनं खलु कृतं वर्तते, परिगण्यते किल, नाम तद्धितेषु किमन्ताः अव्ययत्वं भजन्ते इति चेत् शस्प्रभृतयः प्राक् समासान्तेभ्यः इत्यपि एकं परिगणनम्। अतः तत्र एतेषु परिगणितेषु अन्तर्भावात् अपि अव्ययत्वं च्विप्रत्ययान्तस्य भवति इति केचित्, इति केचन जनाः तत्र कथयन्ति इति भावः। सम्यक् कथयति अग्रे, कृञ्योगे उदाहरति कृष्ण इति। अपि च सम्यक् अत्र अस्य सूत्रस्य सूक्ष्मतयैव अवगमनं भवति। अत्र विशिष्य ये त्रयः धातवः चर्चिताः वर्तन्ते, कृ भू अस्, एतेषाम् अतिविस्तरेण तिङन्ताधिकारे तत्र भ्वादौ चर्चा भविष्यति। अतः सूक्ष्मतया अवगन्तव्यं, यद्यपि सर्वमपि सूक्ष्मतया अवगन्तव्यं, परन्तु भ्वादिप्रकरणे विशिष्टस्य अतीव मुख्यस्य कस्यचित् सिद्धान्तस्य चर्चावेलायां कृभ्वस्तियोगे इत्यत्र एतेषां त्रयाणां धातूनां तत्र उल्लेखः भविष्यति, अथवा पठनीयम् अस्ति तत्रापि मूलं गत्वा। तत्रापि तत्र
एधाञ्चक्रे इति रूपसाधनवेलायाम्। अस्तु, अग्रे कथयति। किमुक्तं? कृञ्योगे उदाहरति, कृञ्योगे उदाहरणं प्रस्तौति इति। किं? कृष्ण इति तत्र कथयति, वस्तुतः अकृष्णः सन् वेषादिना कृष्णभावं प्राप्नोति इत्यर्थः। मूले अस्ति खलु, अकृष्णः कृष्णः सम्पद्यते तं करोति कृष्णीकरोति। नाम यः कृष्णः नास्ति सः कृष्णः सम्पद्यते। पश्यन्तु, सूत्रार्थस्य सङ्गतिं कुर्वन्तु। विकारात्मतां प्राप्नुवत्यां प्रकृतौ कृष्ण इति प्रकृतिः, सा विकारात्मतां प्राप्स्यति। वर्तमानात् विकारशब्दात् स्वार्थे, नाम वर्तमानः यः विकारशब्दः वर्तते स्वार्थे, कृष्ण इति यः शब्दः वर्तते, चिर्वा स्यात्, नाम चिप् प्रत्ययः भवति। अतः कृष्ण अत्र तादृशी प्रकृतिः वर्तते, यस्मात् यस्याः चिप् प्रत्ययः, प्रकृतिः नाम तादृशः मूलशब्दः वर्तते, यस्मात् चिप् प्रत्ययः अस्माभिः कर्तव्यो वर्तते इति भावः। समीचीनम्। अतः तत्र उच्यते, व्याख्याता किं कथयन्नस्ति, वस्तुतः अकृष्णः सन् वेषादिना कृष्णभावं प्राप्नोति इत्यर्थः। न, कृष्णः नास्ति सः, परन्तु तथा वेषः तस्य क्रियते, तथा वेषः तस्य रच्यते, ततः सः तादृशं कृष्णभावं प्राप्नोति इति भावः। अग्रे उच्यते, तं करोति इति। नाम अकृष्णं कृष्णरूपेण सम्पद्यमानं करोति इत्यर्थः। नाम कश्चन अन्यः जनः यः अकृष्णः अस्ति तम् अकृष्णं कृष्णरूपेण सम्पद्यमानं करोति, नाम सः कृष्णरूपेण सम्पन्नः भवतु इति एतादृशं तस्य वेषसन्निविशेषं निर्माति इति भावः। एवं खलु। तर्हि तत्र उच्यते कृष्णीकरोति इति उदाहरणं वर्तते। तर्हि प्रकृते कथं सिद्धिः, अर्थात् कृष्णीकरोति इति रूपं साधनीयं वर्तते। अकृष्णः कृष्णः सम्पद्यते तं करोति इति लौकिकविग्रहः। तर्हि कृष्ण इति प्रकृतिः या वर्तते तस्याः प्रथमान्तात् अथवा कृष्ण इति प्रथमान्तं यद् वर्तते तस्मात् कृभ्वस्तियोगसम्पद्यकर्तृच्युः इत्यनेन सूत्रेण चिप्रत्ययः भवति, तस्य सर्वलोपः। एवं खलु। ततः क्रियाधातोः योगे विषयः अयम् आरब्धः वर्तते। अतः करोति इति क्रियापदमपि साकमेव स्वीकर्तव्यम्। अत्र कृष्ण करोति इत्यवस्थायां तत्र अस्य च्यौ इत्यनेन सूत्रेण कृष्ण इत्यत्र यः णकारोत्तरवर्ती अकारः वर्तते तस्य सूत्रस्य ईकारः भवति, ईदादेशः भवति। एवं खलु। अकारस्य ईकारः जातः चेत् कृष्णी, ततः करोति, कृष्णीकरोति इति रूपं तत्र सिद्धं भवति कृधातोः अनुप्रयोगे। भूधातोः अनुप्रयोगे अपि कृष्णीकरोति इत्येव प्रयोगः तत्र भवति। सम्यक्। अस्धातोः उदाहरणमत्र न भवति, यतोहि अस्धातोः स्थानेपि भू इति आदेशः एव भवति। एवं किल? नैव, अस्ति अग्रे भविष्यति। गङ्गी स्यात् इति अस्ति अस्धातोः। आम्, परन्तु यत्र तस्य स्थाने भू आदेशः न भवति तत्र तु गङ्गी स्यात् इत्येव। अन्यथा यत्र भू आदेशः भवति तत्र तु अस्धातौ सत्यपि तत्र कृष्णी करोति, कृष्णी भवति इत्येव रूपं तत्र भविष्यति। अस्तु, अत्र इमानि उदाहरणानि पुनः स्मरन्तः अग्रिमाणि च यानि उदाहरणानि अत्र सन्ति तेषाम् अपि च ये विशेषाः सिद्धान्तपराः अत्र वर्तन्ते उक्ताः तेषां च विषये वयम् अग्रिमे पाठे तत्र पठिष्यामः।
अयमद्यतनपाठः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे पञ्चदशः पाठः एषः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।